अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति
सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेत् नित्यं प्रातःकाले विशेषतः तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्।